हरि ॐ श्रीगुरुभ्यो नमः हरि ॐ इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये बालकाण्डे द्वात्रिंशः सर्गः ब्रह्मयो निर्महानासीत् कुशो नाम महातपाः अक्लिष्टव्रतधर्मज्ञः सज्जन प्रतिपूजकः सा महात्मा कुलीनायां युक्तायां सुमहाबलान् वैदर्भ्यां जनयामास चतुरः सदृशान् सुतान् कुशाम्बम् भं। कुशनाभं च असूर्तर्जसं वसूम् दीप्तियुक्तान् महोत्सान् क्षत्रधर्म चिकीर्षया तानुवाच कुशः पुत्रान् धर्मिष्ठान् सत्यवादिनः क्रियताम् पालनम् पुत्रा धर्मम् प्राप्यस्यथ पुष्कलम् कुशस्या वचनम् श्रुत्वा चत्वारो लोकसत् माः निवेशं चक्रिरे सर्वे पुराणाम् नृवरास्तदा कुशाम्भस्तु महातेजाः कौशाम्बीम् अकरोत्पुरीम् कुशानाभस्तु धर्मात्मा पुरं चक्रे महोदयम् असूर्तर्जसो नाम धर्मारण्यम् महामतिः चक्रे पुरवरम् राजा वसूनाम गिरिव्रजम् एषा वसुमती नाम वसोस्तस्य महात्मनः एते शैलवराः पञ्च प्रकाशन्ते समन्ततः सुमागधीनदी रम्य मागधान् विश्रुताययौ पञ्चानाम् शैलमुख्यानाम् मध्ये मालेव शोभते सैषा ही मागधीराम वसोस्तस्य महात्मनः पूर्वाभिचरिता रामा सुक्षेत्रा सस्य मालिनी कुशनाभस्तुराजर्षिः कन्या शतम् अनुत्तमम् जनयामास धर्मात्मा घृताच्याम् रघुनन्दन तास्तु यौवनशालिन्यो रूपवत्यः स्वलङ्कृताः उद्यानभूमिम् आगम्य प्रावृषीव शत गायन्त्यो नृत्यमानाश्च वादयन्त्यस्तु राघव आमोदम् परमम् जग्मुर्वराभरणभूषिताः अथ ताश्चारु सर्वाङ्ग्यो रूपेण प्रतिमा भुवि उद्यानभूमिम् आगम्य तारा इव घनान्तरे ताः सर्वागुणसम्पन्ना रूपयौवनसंयुताः दृष्ट्वा सर्वात्मको वायुर् इदं वचनमब्रवीत् अहं वह कामये सर्व भार्या मम भविष्यथ मानुष्यः त्यजतां भावो दीर्घमायुर् अवाप्स्यथ चलं हि यौवनं नित्यं मानुषेषु विशेषतः अक्षयम् यौवनम् प्राप्ता अमर्यश्च भविष्यथ तस्य तद्वचनं श्रुत्वा वायोरक्लिष्टकर्मणः अपाहास्य ततो वाक्यं कन्या शतम् अथाब्रवीत् अन्तश्चरतिभूतानाम् सर्वेषाम् सुरसत्तमा प्रभावज्ञाश्च ते सर्वाः किमर्थम् अवमन्यसे देव समस्ताः पुरसत्तमा स्थानात् च्यावयितुं देवं रक्षामस्तु तपो वयम् मा भूत्सकालो दुर्मेधः पितरं सत्यवादिनम् अवमन्य स्वधर्मेण स्वयं वरं उपास्महे पिता हि प्रभुरस्माकं दैवतं परमं च सः यस्य नो दास्यति पिता स नो भर्ता भविष्यति तासां तु वचनं श्रुत्वा हरिः परमकोपनः प्रविश्य सर्वगात्राणि बभञ्ज भगवान् प्रभुः अरत्नीमात्रा कृतयो भग्नगात्रा भयादिताः ताः कन्या वायुना भग्ना विविशुर् नृपतेर्गृहं प्रविश्य च सुसम्भ्रान्ताः सलज्जाः सास्रलोचनाः स च भग्नाः कन्याः परमशोभनाः दृष्ट्वा दीनास्तदा राज सम्भ्रान्ता इदम् अब्रवीत् किमिदं कथ्यतां पुत्र्यः को धर्मम् अवमन्यते कुब्जाः केन कृताः सर्वाश्चेष्ठन्त्यो नाभिभाषथ एवं राजा विनिश्वस्य समाधिं सन्दधे ततः हरिः ॐ श्रीगुरुभ्यो नमः हरिः ॐ इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये बालकाण्डे द्वात्रिंशः सर्गः सम्पूर्णम्